चण्डिगायी अध अष्टमोऽध्यायः रक्तबीजवध चण्डे जनिहदे दैत्ये मुण्डे जनिबादिते बहुलेषु जसैन्येषु क्षैतेष्वसुरेश्वरः ततक्तोपवराधीनचेदाशुम्भप्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः अद्य सर्वबलैर्दैत्या षडशीतिरुदायुधाः कम्बूनां निर्यान्तु स्वबलैर्वृताः कोडिवीर्याणि पञ्चाशत् असुराणां कुलानि वै शतं कुलानि धूम्राणां निर्गच्छन्तु ममाज्ञया कालकादौर्हृदा मौर्या कालकेयास्तधा सुराः युद्धाय सज्जा निर्यान्तु आज्ञया त्वरिता ममा इत्याज्ञाप्या शुम्भो भैरवशासनः निर्जगाममः सैन्या सहस्रैर्बहुभिर्वृता उत्पादा बहवस्तत्र प्रादुरासन्सहस्रशः युगान्तमेघाववृषुरस्तिशोणितकर्दमं क्रव्यादाव्यनदन्घोरा शिवा शाभिभवा चिरे तानुत्पादाननाधृत्य प्रययौ स हिमाजलम् आयान्तं चण्डिका दृष्ट्वा जास्वनै पूरयामासा धरणी गगनान्तरम् तदसिंहो महानादम् अतीव कृतवान् नृपा खण्डास्वनेन तन्नादमम्बिकाचोपभृङ्गय धनुर्ज्या सिंहखण्डानां जिज्ञे विस्तारिदानना तन्निनादमुपश्रुत्य दैत्यसैन्यश्च दुर्दिशं देवी सरोषै परिवारिताः एतस्मिन्नंदरे भूपा विनाशाय सुरद्विषां भावयामरसिंहानाम् अधिवीर्यबलान्विताः ब्रह्मेश गुहविष्णूनां तथैवेन्द्रस्य शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकां ययुः यस्य देवस्य यद्रूपं यथाभूषणवाहनं तद्वदेव हि असुरान् योद्धुमाययौ हंसयुक्तविमानाग्रे साक्षसूत्रकमण्डलुः आयाता ब्रह्मणः शक्तिर्ब्रह्माणि साभिधीयते माहेश्वरी वृषारूढा त्रिशूलवरधारिणी महादिवलया प्राप्ता चन्द्ररेखा विभूषण कौमारीशक्तिहस्ता च मयूरवरवाहना योद्धुमभ्याययौ यो दैत्यान् अम्बिकागुहरूपिणी तथैव वैष्णवीशक्तिर्गरुडोपरिसंस्थिता शङ्खचक्रगदाशार्ग खड्गहस्ताभ्युपाययौ यज्ञवाराहमतुलं रूपं या बिभ्रदो शक्तिसाप्याययौ तत्र वाराहिं बिभ्रदीदनुं नारसिंही नारसिंहीनृसंहस्य बिभ्रदी सदृशं वभुः प्राप्ता तत्र षडाक्षेप क्षिप्तनक्षत्रसंहतिः वज्रहस्ता तथैवैन्द्री गजराजोपरिस्थिता प्राप्ता सहस्रनयना यथा शक्रस्तथैव सा तदपरिवृदस्ताभिर् ईशानो देवशक्तिभिः हन्यन्तामसुराशीघ्रं मम प्रीत्या चण्डिकां ततो देवी शरीरात्तु विनिष्क्रान्तादिभीषणा चण्डिका शक्तिरत्युग्रा शिवा शतनिनादिनी साचह धूम्रजडिलम ईशानम अपराजिता दोदत्तं गच्छ भगवन पार्षुम शुंभ निशुंभयोः ब्रोहि शुंभं निशुंभं च दानवावदिगर्विदौ येजान्ये दानवास्तत्र युग्धाये समुपस्थितः त्रैहोक्यमिन्द्रोलभदं देवा सन्तु हविर्भुजा यूयं प्रयादपादाळं यदि जीवितुमिच्छधा बले बले पादथ चेद् भवन्तो युद्धकाङ्क्षिणः तदागच्छद तृप्यन्तु मच्छिवा पिशितेन वा यतो नियुक्तो दौत्येन तया देव्या शिवस्वयम् शिवदूदी सागता ते देव्या। भी श्रुवा वजो दिव्या शर्वाख्या महासुराषा पूरीता जगम्मत कायनी स्थिता तत प्रथमेवाग्रे शरशक्तृष्टिवृष्टि ववर्षुता देवी मम रारयः प्रहितान च तान् प्रहितान् बाणान् शूलशक्तिपरश्वधान् चिच्छेदलीलयात्माद धनुर्मुक्तैर्महेषुभि तस्याग्रदस्तधागाणि शूलपादविदारितान् खड्वाङ्गबोधितां शान्यान् कुर्वती व्यजरत्तदा कमण्डलुजलाक्षेपहतवीर्यान् हतौ जसः ब्रह्माणी चागरो शत्रून् येन येन स्म धावति माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्यान् जघानकौमारी तथा शक्त्याधिगोपना ऐन्द्रीकुलिशपादेन चदशोदै दैत्यदानवाः पे भूमौ भूमौ रुधिरोघप्रवर्षिणः तुण्डप्रहारविध्वस्तदंष्टाग्रक्षतवक्षसः वाराहमूर्त्यानपदंश्चक्रेण च विदारिता वाराहूर्त्यापदंश्चक्रेण च विदारिता वाराहमूर्त्यापदंश्चक्रेण च विदारिता नभैर्विदारिदांश्चान्यान् भक्षयन्ती महासुरान् नारसिंही च चाराजौ नादावो न दिगम्बरा चण्डाट्टहासेरसुराः शिवदूत्यभिदूषिताः पेतुर्विदारिदा भूमौ तम सखादा धत्सा ततृगण क्रुद्ध मर्दय महासुरा दृष्ट्युपाविधुर्देवरी सैनिक पलायन परा दृष्ट दैत्यान्तृगणर्दिताभ्याय क्रुद्धो रक्तबीजो महासुरः भागिनेयो महावीर्यस्तयोः शुम्भनिशुम्भयोः क्रोधवत्या सुधो राजन् महाबलपराक्रमः रक्तबिन्दुर्यदा भूमौ पदत्यस्य शरीरतः समुत्पदति मेदिन्यास्तत्प्रमाणो महासुरः ययुधे सगदापाणिरिन्द्रशक्त्या महासुरः तदैश्चेन्द्रिस्वद्रेण रक्तबीजमताडयत् कुलिशेनाहदस्याशु बहुशुस्रावशोणितं समुत्तस्तुस्ततो योधास्तद्रूपास्तत्पराक्रमाः यावन्तः पतितास्तस्य शरीराद्रक्तबिंदव तवंतपुषा जातावीबलिक्रेधुस्तःषा रक्तसंभवा समम मातृभिग्र शस्त्रपादिभीषण पुनश्च वज्रपा शतम से शिरो यदा ववाहरक्तं रक्तं पुरुषास्ततो जाधा सहस्रशः समरे जैनं चक्रेणाभिजघानः गदया ताडयामास ऐन्द्रियमसुरेश्वरं वैष्णवीचक्रभिन्नस्य रुधिरस्रावसम्भवैः सहस्रशो जगद्व्याप्तम् तत्माण महासुर शक्ति जघानकौम माहेश्वरी त्रिशूलेना रक्तबीज महासुर सी गदयाद सर्वाये वाहन पृथक मातृकोप्विष्टो रक्तबीजो महासुर तस्याहदस्य बहुधा शक्तिशूलादिभिर्भुवि पपातयो वैरक्तौ हस्तेन सञ्चतशोऽसुराः असुरैः सकलं जगद्व्याप्तमासीत् ततो देव भयमाजग्मुरुत्तमं ततो बभाशिरेऽन्यून्यं दिवि दिव्यमिमानगाः न जेदृशसम्बभूव भविता महासुरः न वा जगति रक्तवीजमृते सुरं तान् विषण्णान् सुरान् दृष्ट्वा चण्डिकाप्राहसत्वरा उवाचकाळिं चामुण्डे विस्तीर्णवदनं कुरु मच्छस्रपादसम्भूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दो रक्तबिन्दुप्रदीच्छत्वं वक्त्रेणानेन वेगिता तदुत्पन्नान् महासुरान् एवमेष क्षयं दैत्य क्षीणरक्तो गमिष्यति भक्ष्यमाणस्त्वया जोग्रा न चोत्पत्स्यन्ति जापरे

बहुशुश्राशोणित यतस्तण चा मुंडा संप्रदीक्षती मुखे स मुद्दाएस रहासुराधा मुंडा पपो तोणिता दी शूल वज्रेण बाणईरसिभष्टिभ यगहान रक्तबीजम तम चमुंडा पिता शोनितम सपावादा महि प्रस्थे सश्त्र संख्य रक्तबीजो महासूरहा येवमेद च्ययम निदम रक्तबीज द समुद्भवा हा अवापुस्तिदशा नृपा हदे मातृगणस्तस्मिन्नर्तासं मदोद्भदः इति श्रीमार्कण्डेयपुराणे सावर्णिगे मन्वन्दरे देवीमाहात्म्ये रक्तबीजवधो देवी नाम अष्टमोऽध्यायः இது ஸ்ரீ மாடேயபுராணே சாவணிகே மன்வந்தே தவீ மாஹாத்மேன் ரித்தபீஜவோ நம அஷ்டமோமாதீ நமீ பிரசீத பரமேரிசீத பரமேரிலோகமாதே